जात प्राणेन शिरोमयो भोः या वा पृथिवे पयसा पयोभिः ऋतावरे यज्ञये मा पुनेतां बृहद्भ्यः सवितस्त्रभिः वर्षिष्ठैर्देवमन्मभिः अग्नदक्षैः पुनाहिमां येन देवा अपुनतां येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणाम् इदं ब्रह्म पुनेमहे यः पावमानेरध्येते ऋषभ्यः सम्भृतगुं सर्वगं सपूतमश्नाते स्वदितं मातरिष्वनां पावमानेर्यो अध्येते ऋषभ्यः सम्भृतगुं तस्मै सरस्वते दुहे क्षीरगुं सर्प्यर्मधोदगं पावमाने स्वस्तयनेः सुदीर्घाहि पयस्वते ऋषभ्यः सम्भृतो रसः ब्राह्मणे स्वमृतगुं हितं पावमानेर्दिशन्तु नः इमं लोकमथो अमं कामान् समर्धयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदीर्घाहि घृतश्च्युतः ऋषभ्यः सम्भृतो रसः ब्राह्मणे स्वमृतगुं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोऽद्यामगुं हिरण्मयं तेन ब्रह्मविदो वयं पोतं ब्रह्म पुणेमहे इन्द्रसुनेते सामा पुनातो सोमस्वस्त्या वरुणः समेच्य यमो राजा प्रवृणाभिः पुनातु मां जातवेदा मोर्जयन्त्या पुनातो भोर्भुवस्वः तच्छंयोरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातु भेषजं षण्णो अस्त्वद्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। यस्तपासा सत्रमायन्नन्धाना अग्निज्ञस्वार भरन्दः तस्मिन्नहन्निदधेनाक अग्नेयमाहुर्मणावस्तेर्नवर्षिकम् तं पत्न्यभिरणो गच्छेम देवा पुत्रैर्भ्रातृभिरुतव हिरण्यैः नागं गृभ्राणा स्वकृतस्य लोके तृतीयः पृष्ठे अधिरोचने दिवः आवाचो मध्यमरुहद्भुरण्यरयमग्नेस्वत्पातिश्चेतानः पृष्ठे पृथिव्यानिहेतो दवेद्यो ददधस्पदं कृणुतां ये प्रतन्यवाः अयमग्निर्वेरतमो वयोधा सहस्रयो द्योदतमप्रायुज्यन् बिभ्राजमानसलिलस्य मध्य उपप्रयाहि दिव्यानि धामा सम्प्रच्यवध्वमुपसम्प्रयाताग्ने पथो देव यानान् कृणोध्वम् पुनः कृण्वाणा पितरा युवानान् वादाग्नसेप्तयतन्तो मेतम् उद्बुध्यस्वाग्ने प्रतेजागृहे त्वमिष्टापूर्त सज्ञसृजधामयञ्च अस्मिन् सधस्थ अध्युत्तरस्मिन् विश्वे देवायजमानश्च सेदता येन वहति सहस्रं येनाग्ने सर्ववेदसं तेन मयि यज्ञन्नो नय स्मर्देवेषु गन्तवे प्रस्तरेण परिधिना सृजा वेद्या च बर्हिषा ऋचे मयि यज्ञन्नो नय स्मर्देवेषु गन्तवे अयन्ते यो न ऋत्वियो यतो जातो अरोह तथाः तञ्जानन्नग्न आरोहाधानो वर्धयारयम्
अयमिह प्राथमोऽध्याय धातृभर्होता यज्येष्ठो अध्वरेष्वेड्याः यमप्नावानो मृगावो वेरुरुचुर्वणेषु चित्रं बिभ्वं विसेवेश तपश्च तपस्यश्च शैशिरार्तो अग्नारन्दश्लेषासे कल्पेतां यावा पृथिवे कल्पन्तामाप ओषधय कल्पन्तामग्नयः प्रथमम ज्येष्ठ्याय सव्रताः ये अग्नयः समानसोऽन्तराद्यावा पृथिवे इमे शैशिरार्तो अभिकल्पमानो इन्द्रामिव देव अभिसंवेशन्तु तया देवतयोऽङ्गिरस्वध्रुवे सेदतम् परमेष्ठे त्वा साधयतु दिवस्पृष्ठे ज्योतिष्मते विश्वस्मै प्राणायापानाय यानाय विश्वं ज्योतिर्यच्छा सूर्यस्तेऽधिपतिस्तया देवतायाङ्गिरस्वध्रुवासेदा लोकं प्रणच्छद्रं प्रणाथो सेदध्रुवात्वम् इन्द्राग्ने त्वा बृहस्पतिरश्मिन् योना अशेषदन् ता अस्य सोदादोहस सोमग्नश्रेणन्ति पृष्णायः जन्मं देवानां विसस्त्रिष्वारो जने दिवः इन्द्रं विष्णा अवेवृधन् समुद्रव्याज संगिराः रथेदामग्नारथेनां वाजानाग्न सत्पातिं पतिम् प्रोधतश्वानयवस विष्यन्यदामः संवरणव्यस्थात् आदस्य वातो अनोवादे शोचरथस्मते व्रजानां कृष्णमस्ते आयोष्टा सदने साधयाम्यवतश्छायायाज्ञ समुद्रस्य हृदय रश्मिपतिं भास्वते मायां यां भास्य पृथिवीमोर्वन्तरिक्षम् परमेष्ठे त्वा साधयतु दिवस्पृष्ठे यजस्वतीं प्रथस्वतीं दिवं यच्छ दिवं रग्नाः दिवं माहिज्ञसेः विश्वस्मै प्राणायापानाय व्यानाय व्यानाय दानाय प्रतिष्ठाय चरित्राय सूर्यस्त्वाभिपादमह्या स्वस्य छर्दिषा सन्तमेन तया देवतायाङ्गिरस्वध्रुवे सेदतम् सहस्रस्य प्रमासे सहस्रस्य प्रतिमासे सहस्रस्योन्मासे सहस्रासि सहस्रायत्वा नमस्ते रुद्रमन्यव उत दक्षवे नमः बाहुभ्यामुत ते नमः या ते रुद्रशिवादनोरघोरापापकाशने या तन्वासन्ता मया गिरे सन्तापिताकसे यामिकं गिरिन्दहस्ते बिभर्षस्तवे शिवाङ्गे रत्रतां कुर्वाहिज्ञसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाद्या वदामसि यथा नः सर्वमिज्जगत यक्ष्मज्ञ सुमना असत् अध्यावोचदधिभक्ता प्रथमो देव्योऽभिषक् अहेज्ञश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्योधरा च पराशुभा
असव्यस्ताम्र अरुण उत बभ्रस्व मङ्गलः ये चेनग्नारुद्राभितो दक्षश्रुत सहस्रशो वैशाग्यहेलयेमहे असव्यो वसर्पादिनीलग्रेवो विलोहितः उतैनां गोपा दृष्टन्न दृष्टन्मुदहार्यः स दृष्टो मृळयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेघ्लुषे अथो य अस्य सत्त्वानां देव्यो करन्नमः प्रमुञ्च धन्वानस्त्वमुभयोरार्त्न्योर्जाम् याश्च ते हस्त इषवः पराता भगवो वपाम् वेद्यन्धनः कपर्दिनो विशल्यो बाणवां उताम् अनेसन्नस्य या इषा आभुरस्य निषङ्गतिः परिते धन्वनो हेतिरस्मान् रणक्व विश्वताः अथो येषु धिस्तवारे अस्मन्निधेहितम् याते हेतिर्मे लुष्टमहस्ते बभूवते धनोः तयोस्मान् विश्वतस्त्वमयक्ष्मया परे भुजा अवतत्य धनुष्टग्रसहस्राक्षसते शुधे निषेर्य शल्यानां मुखा शिवो न स्वमना भवा नमस्त आयुधायानाददाय धृष्णवे उभाभ्याः मुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधे पितरं मातमातरं मानः प्रियास्तन्वो रुद्ररेरिषः मानस्तोकेतनाय मान आयोगिमानो गोषुमानो अश्वेश्वरेरिषः मानो वेदान् रुद्रभामिनो बधेर्हविष्मन्त सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्यदिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः नमः षष्पिञ्जराय द्विषे मते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमः नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमः नमो रुद्राय ददायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमः नमो रोहिताय स्थपताय वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमः नमो मन्द्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दय देवतेनां पतये नमः नमः कृष्णाय धावते सत्त्वानां पतये नमो नमः सहमानायने व्याधिनेनां पतये नमः नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमः नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषङ्गिन येषु धिमते तस्कराणां पतये नमः नमः सृगायेभ्यो
सद्भ्यो मुष्णतां पतये नमो नमोऽसि मध्यो नक्रञ्चरद्भ्यो विकृन्तानां पतये नमः नमो उष्णेशिने गिरिचराय कुलुञ्चानां पतये नमो नमः केशवभ्यो धन्वायेभ्यश्च वो नमः नमो आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयश्चभ्यो स्यभ्यश्च वो नमः नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपभ्यो जाग्रद्भ्यश्च वो नमः नमः शयानेभ्य आशेनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः श्वेभ्यो श्वापतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगानाभ्यस्त्रिग्रहतेभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमः नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमः नमः क्षत्रेभ्यः संग्रहेतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः नमो निषादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः श्वनेभ्यो मृगयुभ्यश्च वो नमः नमः श्वभ्यश्वपादिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेघृष्टामाय शेषोमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्रियाय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शेभ्याय च नमः ऊर्ध्याय च वश्मन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च बगल्भाय च नमो जघन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वशान्याय च नमः उर्वर्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च स्वरथाय च नमः शूराय च बभेदिने च नमो बिल्बिने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च कनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निषङ्गिणे चेषुधिमते च
नमस्ते क्षेषवे च युधिने च नमस्वायुधाय च सुधन्वने च नमस्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कोप्याय च भट्याय च नमः एध्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वात्याय च रेष्ण्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रवधाय च दोरवधाय च नमो हन्द्रजहनेयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तेभ्याय च कोल्याय च नमः सत्याय च फेन्याय च नमस्य गत्याय च प्रभाह्याय च नमः कृग्नशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तिने च नमः हिरण्याय च प्रपथ्याय च नमो प्रज्ञाय च गोष्ठ्याय च नमः तल्प्याय च गेह्याय च नमो हृद्याय च निवेश्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुष्याय च हरित्याय च नमः पाज्ञसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नमः उद्वरमानाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमः ईशकृद्भ्यो धनुष्कृद्भ्यश्च वो नमः नमो वक्रिकेभ्यो देवानाग्रहृदयेभ्यो नमो विचन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः अनिर्हतेभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहिता आसां प्रजानामेषां पशूनां काचन किञ्चनामामत् इमा रुद्राय तवसे गपर्द्यण क्षयद्वेराय प्रभारामहे मतेः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नानातुरम् याते रुद्रशिवातनो शिवा विश्वाः भेषजे शिवरथस्य भेषजे तयो नो मृळजीवसे परेणो हेते रुद्रस्य व्रजा परिद्वेषस्य दुर्मतिर्महे गोत् अवस्थिरा मघवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृळः मेघोत्तमशिवा तमशिवो न स्वमना भवः परमे वृक्ष आयोधन्निधाय कृत्यं वसान आचारपिनाकं बिभ्रदोदशे विकेरिद्रविलोहित नमस्ते अस्तु भगवः कास्ते सहस्रग्रहेतयोऽन्यमस्मन्निवापन्तु ताः सहस्राणि सहस्रशोभाक्पोस्तव हेतयाः
तासामीशानो भगवत्पराचेनामुखाकृधे असङ्ख्यातसहस्राणि ये रुद्रा अधिभूम्याम् एकाग्रसहस्रयोजने वधन्वानि तन्मसि अस्मिन्माहत्यार्णवेन्तरिक्षे भवा अधि एकाग्रसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवा श्रुतिकण्ठादिवग्ररुद्रा उपश्रुताः एकाग्रसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवा श्रुतिकण्ठा सर्वा अधक्षमाचराः एकाग्रसहस्रयोजने वधन्वानि तन्मसि ये वृक्षेषु षष्पिञ्जरानीलग्रीवा विलोहिताः एकाग्रसहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखासक्तपर्दिनः एकाग्रसहस्रयोजने वधन्वानि तन्मसि ये पथां पाथिरक्षिण ऐलभृदा आयुर्युधाः एकाग्रसहस्रयोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति शुकाहस्तानि शङ्गिणाः एकाग्रसहस्रयोजने वधन्वानि तन्मसि येषु विविध्यन्ति पात्रेषु पिबतो जनान् एकाग्रसहस्रयोजने वधन्वानि तन्मसि एतावन्तश्च भूयाग्रसश्च दिशो रुद्रावेदस्थिरे एकाग्रसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि येषामर्षविषभः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोर्ध्वः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तो तेयं विष्मायश्च नोद्वेष्टतमेषाञ्जम्भे दध्मः अयं दक्षिणा विश्वदेभ्यो यन्तरिक्षे येषा पातैषवः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोर्ध्वः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तो तेयं विष्मायश्च नोद्वेष्टितमेषा गम्भे दध्मः अवोऽस्तु रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषवः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोर्ध्वः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तो तेयं विष्मायश्च नोद्वेष्टितमेषा जम्भे दध्मः ॐ अश्मनोर्जम् यावन्तो वै देवा यज्ञाय पुनतत एव भवनय एवं विद्वान् यज्ञाय पुनीते भवत्येव बहिः पवयित्वान्तः प्रपादयति मनुष्यलोक एवैनं पवयित्वा भूतं देवलोकं प्रणयति अदीक्षित एकया हुत्येत्याहुः सर्वेण च तस्रो होति दीक्षितत्वायसृचा पञ्चमीं पञ्चा अक्षरा पङ्क्तिः पाङ्क्तो यज्ञो यज्ञमेवावरुन्धे आकूत्यै प्रयुजग्नजे स्वाहेत्याहाकु उत्याहि पुरुषो यज्ञमभिप्रयुङ्क्ते यजेयेति मेधायै मनसेऽग्नये स्वाहेत्याह मेधया मनसा पुरुषो यज्ञमभिगच्छति सरस्वत्यै पूष्णे अग्नये स्वाहेत्याह वाग्वै सरस्वती पृथिवी पूषा वाचैव पृथिव्या यज्ञं प्रयुङ्क्त आपो देवीर्बृहतीर्विश्वशम्भुव इत्याह या वै वर्ष्यास्ताः
आपो देवीर्बृहति विश्वशम्भुवो यदेतद्यजुर्न ब्रूयात् दिव्या आपोषा अन्ता इमं लोकमागच्छेयुः आपो देवीर्बृहतिर्विश्वशम्भुव इत्याहास्मा एवैना लोकाय शमयति तस्माच्छान्ता इमं लोकमागच्छन्ति द्यावा पृथिवी इत्याहद्यावा पृथिव्योर्हि यज्ञ उर्वन्तरिक्षमित्याह अन्तरिक्षे हि यज्ञो बृहस्पतिर्नो हविषा वृधात्वित्याह ब्रह्म वै देवानां बृहस्पतिर्ब्रह्मणैवास्मै यज्ञमबन्धे यद्ब्रूयाद्विधेरिति यज्ञस्थानुमृच्छेत् वृधात्वित्याह यज्ञस्थानुमेव परिवृणक्ति प्रजापतिर्यज्ञमसृजत सोऽस्मात् सृष्टः पराङ्गैत् सप्रयजुरव्लीनात् प्रसामतमृगुदयच्छद्यदृगुदयच्छत्तदौ उद्ग्रहणस्य उद्ग्रहणत्वमृचा जुहोति यज्ञस्योद्यत्या अनुष्टुप्छन्दसामुदयच्छदित्याहुस्तस्मादनुष्टुभा जुहोति यज्ञस्योद्यत्यै द्वादशवात्सबन्धान्युदयच्छन्नित्याहुः तस्माद्वादशभिर्वात्सबन्धविदो दीक्षयन्ति सा वा एषर्गनुष्टुग्वागनुष्टुक् यदेतयर्चा दीक्षयति वाचैवैनगं सर्वया दीक्षयति विश्वे देवस्य नेतुरित्याह सावित्र्येतेन मर्तो वृणीत सख्यमित्याह पितृदेवत्यैतेन विश्वे राज इषुध्यसीत्याह वैश्वदेव्येतेन द्युम्नं वृणीत पुष्यस इत्याह पौष्ण्येतेन सा वा एषर्क्सर्वदेवत्या यदेतयर्चा दीक्षयति सर्वाभिरेवैनं देवताभिर्दीक्षयति सप्ताक्षरं प्रथमं पदमष्टाक्षराणि त्रीणि यानि त्रीणि तान्यष्टावुपयन्ति यानि चत्वारि तान्यष्टौ यदष्टाक्षरा तेन गायत्री यदेकादशाक्षरा तेन त्रिष्टुग्यद्वादशाक्षरा तेन जगति सा वा एषर्क्सर्वाणि छन्दागुंसि यदेतयर्चा दीक्षयति सर्वेभिरेवैनं छन्दोभिर्दीक्षयति सप्ताक्षरं प्रथमं पदगं सप्तपदा शक्वरी पशवः शक्वरी पशूनेवावरुन्धे कस्मादक्षरादना आप्तं प्रथमं पदं तस्माद्यद्वाचो न आप्तं तन्मनुष्या उपजीवन्ति पूर्णया जुहोति पूर्ण इव हि प्रजापतिः प्रजापतेराप्यै न्यूनया जुहोति न्यूनाद्भिः प्रजापतिः प्रजा असृजत प्रजानागं सृष्ट्यै ऋक्सामे वै देवेभ्यो यज्ञायातिष्ठमाने कृष्णो रूपं कृत्वा पक्रम्यातिष्ठता ते मन्यन्तयं वा इमे उपावर्त्यतस्स इदं भविष्यतीति ते उपामन्त्रयन्त ते अहोरात्रयोर्महिमानमपनिधाय देवानुपावर्तेतामेष वा रुचो वर्णो यच्छुक्लं कृष्णाजिनस्यैषसां नो यत्कृष्णवृक्सामयोः शिल्पेऽस्थ इत्याहर्क्सामे एवावरुन्ध एष वा अह्नो वर्णो यच्छुक्लं कृष्णाजिनस्यैष रात्र्या यत्कृष्णं यदेवैनयोस्तत्रन्यक्तं तदेवावरुन्धे कृष्णाजिनेन दीक्षयति ब्रह्मणो वा एतद्रूपं यत्कृष्णाजिनं ब्रह्मणैवैनं दीक्षयति इमान् धियगं शिक्षमाणस्य देवेत्याह यथा यजुरेवैतद्गर्भो वा एष यद्दीक्षित उल्बं वा सः प्रोर्नुते तस्मात् गर्भाः प्रावृता जायन्ते न पुरा सोमस्य क्रयादपोऽर्न्वीत यत्पुरा सोमस्य क्रयादपोऽर्न्वीत गर्भाः प्रजानां परापातुकास्युः क्रीते सोमे पोऽर्नुते जायत एव तदथो यथा वसीयागं सम्प्रत्यपोर्नुते तादृगेव तदङ्गिरसः सुवर्गं लोकं यन्त ऊर्जं व्यभजन्त ततो यदत्यशिष्यत ते शरा अभवन्नूर्ग्वैशराः यच्छरमयी मेखला भवत्यूर्जमेवावरुन्धे ऊर्ग्वैशरा यच्छरमयी मेखला भवत्यूर्जमेवावरुन्धे मध्यतः सन्नह्यति मध्यत एवास्मा ऊर्जं दधाति तस्मा अन्मध्यत ऊर्जा भुञ्जत ऊर्ध्वं वै पुरुषस्य नाभ्यै मेध्यमवाची नम मेध्यं यन्मध्यतः सन्नह्यति मेध्यं चैवास्य मेध्यं च व्यावर्तयतीन्द्रो वृत्राय वज्रं प्राहरत् सत्रेधाव्यभवत्स्भ्यस्तृतीयगं रथस्तृतीयं यूपस्तृतीयं ये एन्तः शरा अशीर्यन्त ते शरा अभवन्तच्छरा नागं शरत्वं वज्रो वै शराः क्षुत्खलु वै मनुष्यस्य भ्रातृव्यो यच्छरमयी मेखला भवति
वज्रेणैव साक्षाच्छुधं भ्रातृव्यं मध्यतोपहते त्रिवृद्भवति त्रिवृद्वै प्राणस्त्रिवृतमेव प्राणं मध्यतो यजमाने दधाति पृथ्वी भवति रज्जूनां व्यावृत्यै मेखलया यजमानं दीक्षयति योक्त्रेण पत्नीं मिथुनत्वाय यज्ञो दक्षिणामभ्यध्यायत्तागं समभवत्तदिन्द्रो चायत्सो मन्यता यो वा इतो जनिष्यते स इदं भविष्यतीति तां प्राविशत्तस्या इन्द्र एवाजायतसो मन्यत यो वै मदितो परो जनिष्यते स इदं भविष्यतीति तस्या अनुमृश्य यो निमाच्छिनत्सा सूतवशा भवत्तत्सूतवशायै जन्म तागं हस्तेऽन्यवेष्टयत तां मृगेषु न्यदधात् सा कृष्णविषाणा भवते इन्द्रस्य योनिरसिमामाहि गंसीरिति कृष्णविषाणा प्रयच्छति स योनिमेव यज्ञं करोति स योनिन्दक्षिणागं स योनिमिन्द्रगं स योनित्वाय कृष्यैत्वा सस्याय इत्याह तस्मादकृष्णपच्या ओषधयः पच्यन्ते सुपिप्पलाभ्यस्त्वौषधीभ्य इत्याह तस्मादोषधयः फलं गृह्णन्ति यद्भस्तेन कण्डूयेत पामनं भावुकाः प्रजास्युर्यत्स्मयेत नग्नं भावुकाः कृष्णविषाणया कण्डूयतेऽपि गृह्य स्मयते प्रजाना अङ्गोपीठाय न पुरा दक्षिणाभ्यो नेतो कृष्णविषाणामवचिर्तेद्यत्पुरा दक्षिणाभ्यो नेतो कृष्णविषाणामवचिर्तेद्योनिः प्रजाना अम्परा पातुका स्यान्नीतासु दक्षिणासु चात्वाले कृष्णविषाणां प्रास्यति यो निर्वै यज्ञस्य चात्वालं योनिः कृष्णविषाणा यो नावेव योनिन्दधाति यज्ञस्य स योनित्वाय वाग्वै देवेभ्योपाक्रामद्यज्ञायातिष्ठमाना सा वनस्पतीन् प्राविशत् सैषा वाग्वनस्पतिषु वदति या दुन्दुभौ या तूणवे या वीणायां यद्दीक्षितदण्डं प्रयच्छति वाचमेवावरुन्ध औदुम्बरो भवत्यूर्ग्वा उदुम्बर ऊर्जमेवावरुन्धे मुखेन सम्मितो भवति मुखत एवास्मा ऊर्जं दधाति तस्मान्मुखत ऊर्जा भुञ्जते क्रीते सोमे मैत्रावरुणाय दण्डं प्रयच्छति मैत्रावरुणो हि पुरस्तादृत्विग्भ्यो वाचं विभजति तामृत्विजो यजमाने प्रतिष्ठापयन्ति स्वाहा यज्ञं मनसेत्याह मनसा हि पुरुषो यज्ञमभिगच्छति स्वाहा द्यावा पृथिवीभ्यामित्याह द्यावा पृथिव्योर्हि यज्ञस्वाहोरोरन्तरिक्षादित्याह अंतरिक्षे हि यज्ञस्वाहा यज्ञं वातादारभ इत्याहायं वाव यः पवते स यज्ञस्तमेव साक्षादारभते मुष्टीकरोति वाचं यच्छति यज्ञस्य धृत्या अधीक्षिष्टायं ब्राह्मण इति त्रिरुपागिष्वाह देवेभ्य एवैनं प्राह त्रिरुच्चैरुभयेभ्यः एवैनं देवमनुष्येभ्यः प्राह न पुराणक्षत्रेभ्यो वाचं विसृजेद्यत्पुराणक्षत्रेभ्यो वाचं विसृजेद्यज्ञं विच्छिन्द्यात् उदितेषु नक्षत्रेषु व्रतं कृणुतेति वाचं विसृजति यज्ञव्रतो वैदीक्षितः यज्ञमेवाभिवाचं विसृजति यदि विसृजेद्वैष्णवीमृचमनुब्रूयात् यज्ञो वै विष्णुर्यज्ञेनैव यज्ञगं सन्तनोति दैवीं धियं मनामः इत्याह यज्ञमेव तन्मृदयति सुपाराणो असद्वश इत्याह व्युष्टिमेवावरुन्धे ब्रह्मवादिनो वदन्ति होतव्यं दीक्षितस्य गृहा इनहोतव्या मिति हविर्वैदीक्षितो यज्जुहुयाद्यजमानस्यावदाय जुहुयात् यन्न जुहुयाद्यज्ञपरुरन्तरियाद्ये देवा मनोजाता मनोयुज इत्याह प्राणा वै देवा मनोजाता मनोयुजः तेष्वेव परोक्षं जुहोति तन्नेव हुतन्नेवाहुतग् स्वपन्तं वै दीक्षितगं रक्षागं सजिघागं सञ्चग्निः खलु वै रक्षोहाग्ने त्वगं सुजागृहि वयगं सुमन्दिषे महीत्याहाग्निमेवाधिपां कृत्वा स्वपिति रक्षसामपहत्या अव्रत्यमिव वा एष करोति यो दीक्षितस्वपिति त्वमग्ने व्रतपा असीत्याहाग्निर्वै देवानां व्रतपतिः स एवैनं व्रतमालं भजति देव आमर्त्येष्वेत्याह देवोऽह्येष सन्मर्त्येषु त्वं यज्ञेष्वीड्य इत्याहैतगं हि यज्ञेष्वीडते पवै
दीक्षितात्सु शुपुष इन्द्रियं देवताः क्रामन्ति विश्वे देवा अभिमामाववृत्रन्नित्याहेन्द्रियेणैवैनं देवताभिः सन्नयति यदेतद्यजुर्न ब्रूयाद्यावत एव पशूनभिदीक्षेत तावन्तोऽस्य पशवस्यूरा स्वे यत्सोमा भूयो भरेत्याह परिमितानेव पशूनवरुन्धे चन्द्रमसि मम भोगाय भवेत्याह यथा देवतमेवैनाः प्रतिगृह्णाति वायवे एत्वा वरुणाय त्वेति यदेवमेतानानुदिशेत् अयथा देवतं दक्षिणागमयेदा देवताभ्यो वृश्चेत यदेवमेता अनुदिशति यथा देवतमेव दक्षिणागमयति न देवताभ्य आवृश्यते देवीरापो अपान्नपादित्याः यद्वोमेध्यं यज्ञयगं स देवं तद्वोमावक्रमिषमिति वा वै तदाह अच्छिन्नं तन्तुं पृथिव्या अनुगेशमित्याह सेतुमेव कृत्वात्येति देवा वै देवयजनमध्यवसा यदिशो न प्राजानन्ते एन्यो अन्यमुपाधावन् त्वया प्रजानामत्वयेति तेदित्यागं समध्रियन्तत्वया प्रजानामेति सा ब्रवीद्वरं वृणे मत्प्रायना एव वो यज्ञामदुदयना असन्निति तस्मादादित्यः प्रायणीयो यज्ञानामादित्य उदयनीयः पञ्चदेवता यजति पञ्चदिशो दिशां प्रज्ञा अत्या अथो पञ्चाक्षरा पङ्क्तिः पाङ्क्तो यज्ञो यज्ञमेवावरुन्धे पथ्यागस्वस्तिमयजन् प्राचीमेव तया दिशं प्राजानन्नग्निना दक्षिणा सोमेन प्रतीचीगं सपित्रोदीचीमदित्योर्ध्वा पथ्यागस्वस्तिं यजति प्राचीमेव तया दिशं प्रजानाति पथ्यागस्वस्तिमिष्ट्वाग्निशोमौ यजति चक्षुषी वा एते यज्ञस्य यदग्निशोमौ ताभ्यामेवानुपश्यति अग्निशोमा विश्वा सवितारं यजति सवितृप्रसूत एवानुपश्यति सवितारमिष्ट्वादितिं यजतीयं वा अदितिरस्यामेव प्रतिष्ठायानुपश्यत्यदितिमिष्ट्वा मारुतिमृचमन्वाह मरुतो वै देवानां विशो देव विशं खलु वै कल्पमानं मनुष्य विषमनुकल्पते यन्मारुतिमृचमन्वाह विशां क्लृप्त्यै ब्रह्मवादिनो वदन्ति प्रयाजवदननु याजं प्रायणीयं कार्यमनु याजवद प्रयाजमुदयनीयमिति मे वै प्रयाज अमी अनु याजा सैव सा यज्ञस्य सन्ततिस्तत्तथा न कार्यमात्मा वै प्रयाजाः प्रजानुयाजा यत्प्रयाजानन्तर्यादात्मानमन्तर्यात् यदनुयाजानन्तर्यात् प्रजामन्तर्याद्यतः खलु वै यज्ञस्य विततस्य न क्रियते तदनु यज्ञः परा भवति यज्ञं परा भवन्तं यजमानो न परा भवति प्रयाजवदेवानुयाजवत्प्रायणीयं कार्यं प्रयाजवदनुयाजवदुदयनीयम् नात्मानमन्तरेति न प्रजान्न यज्ञः परा भवति न यजमानः प्रायणीयस्य निष्कास उदयनीयमभि निर्पपति सैव सा यज्ञस्य सन्ततिर्याः प्रायणीयस्य याज्या यत्ता उदयनीयस्य याज्याः कुर्यात् पराङ्गमुन् लोकमारोहेत् प्रमायुकः स्यात् याः प्रायणीयस्य पुरोऽनुवाक्या अस्ता उदयनीयस्य याज्या करोत्यस्मिन्नेव लोके प्रतितिष्ठति कद्रूश्च वै सुपर्णी च आत्मरूपयोरस्पर्धेतागुं सा कद्रूः सुपर्णीमजयत् सा ब्रवीत् तृतीयस्यामितो दिवि सोमस्तमाहरतेनात्मानं निष्क्रीणीष्वेतीयं वै कद्रूरसौ सुपर्णी छन्दागुंसि सौपर्णेया सा ब्रवीदस्मै वै पितरौ पुत्रान् बिभृतस्तृतीयस्यामितो दिवि सोमस्तमाहरतेनात्मानं निष्क्रीणीष्व इति मा कद्रूरवोचदिति जगत्युदपतत् इति मा कद्रूरवोचदिति जगत्युदपतच्चतुर्दशाक्षरा सती सा प्राप्यन्यवर्तत तस्यै द्वे अक्षरे अमीयेता सा पशुभिश्च दीक्षया चागच्छत्तस्माज्जगति छन्दसा पशव्यतमा तस्मात् पशुमन्तं दीक्षोपनमति त्रिष्टुगुदपतत्रयोदशाक्षरा सती सा प्राप्यन्यवर्तत तस्यै द्वे अक्षरे अमीयेतागुं सा दक्षिणाभिष्ट तपसा चागच्छत्तस्मात् त्रिष्टुभो लोके माध्यन्दिने सवने दक्षिणानीयन्त एतत् खलु वावतप इत्याहुर्यस्वन्ददातीति गायत्र्युदपतच्चतुरक्षरा सत्यजया ज्योतिषा तमस्य अजाभ्यरुन्ध
तदजाय अजत्वगं सासो मञ्चाहरच्चत्वारि चाक्षराणि साष्टाक्षरा समपद्यत ब्रह्मवादिनो वदन्ति कस्मात् सत्याद् गायत्री कनिष्ठा छन्दसागं सति यज्ञमुखं परियायेति ॐ ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लिप्तं क्लिप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागिस्तेजस्वानातपग्युस्तपन्नभिस्तपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः అలివేణిని పెళ్ళాడవయా అలివేణిని పెళ్ళాడవయా చెలుల విన్నపము చేకొనవయ్యా అలివేణిని పెళ్ళాడవయా చెలుల విన్నపము చేకొనవయ్యా అలివేణిని పెళ్ళాడవయా సొలపుల తొలి తొలి చూచిన చూపులు కొలది మీరను సొలపుల తొలి తొలి చూచిన చూపులు కొలది మీరను చెలిని చేతులను చేసిన సన్నలు చెలిని చేతులను చేసిన సన్నలు తలపగ తలుగడ తలవారాయ అలివేణిని పెళ్ళాడవయా చెలుల విన్నపము చేకొనవయ్యా అలివేణిని పెళ్ళాడవయా
वै नत्तगं सोममाः क्रियमाणम् गन्धर्वो विश्वावसुः पर्यमुष्णात् स तिस्रो रात्रिः परिमुषितो वसत् तस्मात् तिस्रो रात्रिः क्रीतः सोमो वसति ते देवा अब्रुवन् स्त्रीकामा वै गन्धर्वा स्त्रिया निष्क्रीणामेति ते वाचग्स्त्रियमेकहायनीम् कृत्वा तया निरक्रीणन् सारोहिद्रूपं कृत्वा गन्धर्वेभ्योपक्रम्यातिष्ठत् तद्रोहितो जन्मते देवा अब्रुवन्नपयुष्मदक्रमीन्नास्मानुपावर्तते विह्वयामः इति ब्रह्मगन्धर्वा अवदन्न गायन् देवाः सा देवान् गायत उपावर्तत तस्माद्गायन्तग्स्त्रियः कामयन्ते कामुका एनग्स्त्रियो भवन्ति य एवं वेदाथो य एवं विद्वानपि जन्येषु भवति तेभ्य एव ददत्युत यद्बहुतया भवन्त्येकहायन्या क्रीणाति वाचैवैनगं सर्वया क्रीणाति तस्मादेकहायना मनुष्या वाचं वदन्त्यकूटया कर्णया काणया श्लोणया सप्तशफया क्रीणाति सर्वयैवैनं क्रीणाति यच्छ्वेतया क्रीणीयाद्दुश्चर्मा यजमानः स्यात् यत्कृष्णयानुस्तरणी स्यात् प्रमायुको यजमानः स्याद्यद्विरूपया वार्त्रघ्नी स्यात् स वाण्यञ्जिनीयात्तं वाण्योजनीयादरुणया पिङ्गाक्ष्या क्रीणाति एतद्वै सोमस्य रूपग्स्वयैवैनं देवतया क्रीणाति तद्हिरण्यमभवत्तस्मादद्भ्यो हिरण्यं पुनन्ति ब्रह्मवादिनो वदन्ति कस्मात् सत्यादनस्थिकेन प्रजाः प्रवीयन्ते स्थन्वती इर्जायन्त इति यद्धिरण्यं घृते वधाय जुहोति तस्मादनस्थिकेन प्रजाः प्रवीयन्ते स्थन्वती इर्जायन्ते एतद्वा अग्नेः प्रियन्धामयद्घृतन्ते जो हिरण्यमियन्ते शुक्रतनूरिदं वर्च इत्याह स तेजसमेवैनगुं सतनुं करोत्यथो संभरति एवैनं यदबद्धमवदध्याद्गर्भाः प्रजानां परापातुकास्युर्बद्धमवदधाति गर्भाणां धृत्यै निष्टर्क्यं बध्नाति प्रजानां प्रजननाय वाग्वा एषा यत्सोमक्रयणी ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वै शीर्षण्याः प्राणाः प्राणादीक्षात् प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा